भक्तामर स्तोत्र। भक्तामर प्रणतमौलिमणि प्रभाणा मुद्योतकं दलित पाप तमो वितानं सम्यक् प्रणम्य जिनपादयुगं युगादा वालम्बनं भवजले पततां जनानां। यः संस्तुतः सकलवाङ्मय तत्त्वबोधा दुद्भूत बुद्धिपटुभिः सुरलोकनाथै स्तोत्रै जगत्त्रितय चित्तहरैरुदारै स्तोष्यै किलाहमपि तं प्रथमं जिनेन्द्रम्। बुद्ध्या विनापि विबुधार्चित पादपीठ स्तोतुं समुद्यतमतिर्विगतत्रपोऽहम्। बालं विहाय जलसंस्थितमिन्दुबिम्ब मन्यः क इच्छति जनः सहसा ग्रहीतुम्। वक्तुं गुणान् गुणसमुद्र शशाङ्क कान्तान् कस्ते क्षमः सुरगुरु प्रतिमोऽपि बुद्ध्या। कल्पान्त काल पवनोद्वत नक्रचक्रम् को वा तरीतुमलमम्बुनिधिं भुजाभ्याम्। सोऽहं तथापि तव भक्तिवशान्मुनीश कर्तुं स्त्वं विगत शक्तिरपि प्रवृत्तः। प्रीत्यात्मवीर्यमविचार्य मृगी मृगेन्द्रम् नाभ्येति किं निज शिशोः परिपालनार्थम्। अल्पश्रुतं श्रुतवतां परिहासधाम त्वद्भक्तिरेव मुखरीकुरुते बलान्माम्। यत्कोकिलः किल मधौ मधुरं विरौति तच्चामृचारुकलिका निकरैकहेतु। त्वत्संस्तवेन भवसन्तति सन्निबद्धम् पापं क्षणात् क्षमुपैति शरीरभाजाम्। आक्रान्तलोकमलिनीलमशेषमाशु सूर्यांशु भिन्नमिव शार्वरमन्धकारम्। मत्वेति नाथ तव संस्तवनं मयेद मारभ्यते तनुधियापि तव प्रभावात्। चेतो हरिष्यति सतां नलिनी दलेषु मुक्ता फलद्युतिमुपैति ननूदबिन्दुः। आस्तामतस्त्वनमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति। दूरे सहस्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जि। नात्यद्भुतं भुवनभूषण भूतनाथै भूतैर्गुणैर्भुवि भवन्तमभीष्टुवन्तः। तुल्या भवन्ति भवतो ननु तेन किं वा भूत्याश्रितं य इह नात्मसमं करोति। दृष्ट्वा भवन्तमनिमेष विलोकनीयं नान्यत्र तोषमुपयाति जनस्य चक्षुः। पीत्वा पयः शशिकरदुतिदुग्धसिन्धोः क्षारं जलं जलनिधेरसितुं क इच्छेत्। यः शान्तरागरुचिभिः परमाणुभिस्त्वं निर्मापितस्त्रिभुवनैकललामभूतः। तावन्त एव खलु तेऽप्यनवः पृथिव्यां यत्ते समानमपरं न हि रूपमस्ति। वक्त्रं क्व ते सुरनरोरगनेत्रहारी निःशेष निर्जित जगत्त्रितयोपमानम्। बिम्बं कलङ्कमलिनं क्व निशाकरस्य यद्वासरे भवति पाण्डुपलाशकल्पम्। सम्पूर्णमण्डल शशाङ्क कलाकलाप शुभ्रा गुणास्त्रिभुवनं तव लङ्घयन्ति। ये संश्रितास्त्रिजगदीश्वरनाथमेकं कस्ता निवारयति सञ्चरथो यथेष्टम्। चित्रं किमत्र यदि ते त्रिदशाङ्गनाभि नीर्तं मनागपि मनो न विकारमार्गम्। कल्पान्तकालमरुता चलिताचलेन किं मन्दराद्रिशिखरं चलितं कदाचित्। निर्धूमवर्तिर्पवर्जित तैलपूरः कृत्स्नं जगत्त्रयमिदं प्रकटीकरोषि। गम्यो न जातु मरुतां चलिताचलानां। दीपोपरस्त्वमसि नाथ जगत्प्रकाशः। नास्तं कदाचिदुपयासि न राहुगम्यः स्पष्टीकरोषि सहसा युगपज्जगन्ति। नाम्भोधरोधर निरुद्ध महाप्रभावः सूर्यातिशायि महिमासि मुनीन्द्रलोके। नित्योदयं दलितमोहमहान्धकारम् गम्यं न राहुवदनस्य न वारिदानाम्। विभ्राजते तव मुखाब्जमनल्पकान्ति विद्योतय जगदपूर्व शशाङ्कबिम्बम्। किं शर्वरेषु शशिनान्नै विवस्वता वा युष्मन्मुखेन्दुदलितेषु तमस्सु नाथ। निष्पन्नशालि वनशालिनि जीवलोके कार्यं कियज्जलधरैर्जलभारनम्रः। ज्ञानं यथा त्वयि विभाति कृतावकाशम् नैवं तथा हरिहरादिषु नायकेषु। तेजः स्फुरन्मणिषु याति यथा महत्त्वम् नैवं तु काचिशकले किरणाकुलेऽपि। मन्ये वरं हरिहरादय एव दृष्टा दृष्टेषु येषु हृदयं त्वयि तोषमेति। किं वीक्षितेन भवता भुवि येन नान्यः कश्चिन्मनोहरति नाथ भवान्तरेऽपि। त्रीणां शतानि शतशो जनयन्ति पुत्रान् नान्यासुतं त्वदुपमं जननी प्रसूता। सर्वा दिशो ददधिभानि सहस्ररश्मिं प्राच्येव दिग्जनयति स्फुरदंशुजालम्। त्वामामनन्ति मुनयः परमं पुमांस मादित्यवर्णममलं तमसः पुरस्तात्। त्वामेव सम्यगुपलभ्य जयन्ति मृत्युं नान्यः शिवः शिवपदस्य मुनीन्द्रपन्थः। त्वां वयं विभुमचिन्त्यमसङ्ख्यमाद्यं ब्रह्माणमीश्वरमनन्तमनङ्गकेतुं योगीश्वरं विदितयोगमनेकमेकं ज्ञानस्वरूपममलं प्रवदन्ति सन्तः। बुद्धस्त्वमेव विबुधार्चित बुद्धिबोधात् त्वं शङ्करोऽसि भुवनत्रय शङ्करत्वात्। धातासि धीर शिवमार्गविधिर्विधानात् व्यक्तं त्वमेव भगवन् पुरुषोत्तमोऽसि। तुभ्यं नमस्ति भुवनार्थिहराय नाथ तुभ्यं नमः क्षितितलामलभूषणाय। तुभ्यं नमस्त्रिजगतः परमेश्वराय तुभ्यं नमो जिन भवोदधिशोषणाय। को विस्मयोऽत्र यदि नाम गुणैरशेषै त्वं संश्रितो निर्वकाशतया मुनीश। दोषैरुपात्त विविधाश्रय जात गर्वै स्वप्नान्तरेऽपि न कदाचिदपीक्षितोऽसि। उच्चैरशोकतरु संश्रितमुन्मयूख मा भाति रूपममलं भवतो नितान्तम्। स्पष्टोल्लसत्किरणमस्ततमो वितानम् बिम्बं रवेरिव पयोधर पार्श्ववर्ति। सिंहासने मणिमयूखशिखा विचित्रे विभ्राजते तव वपुः कनकावदातम्। बिम्बं वियद्विलसदंशुलता वितानम् तुङ्गोदयादृशिरसीव सहस्ररश्मिः। कुन्दावदात चलचामर चारुशोभम् विभ्राजते तव वपुः कलधौतकान्तम्। उद्दच्छशाङ्कशुचिनिर्झरवारिधार मुच्चस्तटं सुरगिरेरिव शातकुम्भम्। छत्रे त्रयं तव विभाति शशाङ्ककान्त मुच्चैस्थितं स्थगित भानुकर्प्रतापम्। मुक्ताफल प्रकरजाल विवृद्धशोभम् प्रख्यापय त्रिजगतः परमेश्वरत्वम्। गम्भीरताररवपूरित दिग्विभागस्। त्रैलोक्यलोक शुभ संगम भूति दक्ष सद्धर्म राज जय घोषण घोष कहसन खेदुन्दुभिर्ध्वनति ते यशस प्रवादि मन्दार सुन्दर नमेरु सुपारिजात सन्तानकादि कुसुमोत्कर वृष्टिरुद्धा गन्धोदबिन्दु शुभ मन्द मरुत्प्रपाता दिव्या दिवः पतति ते वचसां ततेर्वा शुम्भत्प्रभावलय भूरि विभा विभोस्ते लोकत्रये द्युतिमतां द्युतिमाक्षिपन्ति प्रोद्धदिवाकर निरन्तर भूरि संख्या दीप्त्या जयत्यपि निशामपि सोम सौम्याम् स्वर्गापवर्ग गम मार्ग विमार्ग निष्ठः सद्धर्म तत्त्व कथनैक पटुस्त्रिलोक्यः दिव्य ध्वनिर्भवति ते विशदार्थ सर्व भाषा स्वभाव परिणाम गुणः प्रयोज्यः उन्निद्रहेम नव पंकज पुंज कान्ति पर्युल्लसन्नख मयूख शिखाभिरामौ पादौ पदानि तव यत्र जिनेन्द्र धत्तः पद्मानि तत्र विबुधाः परिकल्पयन्ति इत्थं यथा तव विभूतिर्भुजिनेन्द्र धर्मोपदेशन विधौ न तथा परस्य यादृक् प्रभादिन कृतः प्रहतान्धकारा तादृक् कुतो ग्रहगणस्य विकासिनोऽपि शच्योतनं दविल विलोल कपोलमूलम् मत्त भ्रमद्भ्रमरनाद विवृद्ध कोपम् ऐरावताभमिभमुद्धतमापतन्तम् दृष्ट्वा भयं भवति नो भवदाश्रितानाम् भिन्ने कुम्भगलदुज्ज्वल शोणिताक्त मुक्ता फल प्रकर भूषित भूमि भागः बद्ध क्रमः क्रमगतं हरिणाधिपोऽपि न क्रामति क्रमयुगाचल संश्रितं ते कल्पान्त काल पवनोदत वहि कल्पम् दावानलं ज्वलितमुज्ज्वलमुत्स्फुलिङ्गम् विश्वं जिगत्सुमिव सम्मुखमापतन्तम् त्वन्नाम कीर्तन जलं शमयत्यशेषम् रक्ते क्षणं समद कोकिल कण्ठनीलम् क्रोधोद्धतं फणिनमुत्फणमापतन्तम् आक्रामति क्रमयुगेन निरस्त शङ्कस्त्वन्नाम नागदमनी हृदि यस्य पुंसः वल्गतुरङ्ग गज गर्जित भीमनाद माजो बलं बलवतामपि भूपतीनाम् उद्दिवाकर मयूख शिखापविद्धम् त्वत्कीर्तनात्तम इवाशुभिदामुपैति कुन्ताग्रभिन्न गज शोणित वारिवाह वेगावतार तरुणातुर्योध भीमे युद्धे जयं विजित दुर्जय जेय पक्षास् त्वत्पाद पङ्कज वनाश्रयिनो लभन्ते आम्भो निधो शुभित भीषण नक्र चक्र पाठेन पीठ भयदोल्वण वाडवाङ्नो रङ्गतरङ्ग शिखर स्थित यान पात्रास् त्रासं विहाय भवतः स्मरणात् व्रजन्ति उद्भूत भीषण जलोदर भार भुग्नः शोच्यां दशामुपगताश्च्युत जीविताशः त्वत्पाद पङ्कज रजो मृत दिग्ध देहा मृता भवन्ति मकर ध्वज तुल्य रूपः आपादकण्ठ मुरु शृङ्खल वेष्टिताङ्गा गाढं बृहन्निगड कोटि निघृष्ट जङ्गः त्वन्नाम मन्त्र मनिषं मनुजः स्मरन्तः सदः स्वयं विगत बन्ध भया भवन्ति मत्त द्विपेन्द्र मृगराज दवानलाहि संग्राम वारिधि महोदर बन्धनोत्थम्। तस्याशु नाशमुपयाति भयं भियेव यस्तावकं स्त्वमिमं मतिमानधीते। स्तोत्रे सृजं तव जिनेन्द्र गुणैर्निबद्धा भक्त्या मया रुचिरवर्ण विचित्र पुष्पां दत्ते जनो य इह कण्ठगतामजस्रम् तं मानतुङ्गमवशासमुपैति लक्ष्मीः। तं मानतुङ्गमवशासमुपैति लक्ष्मीः। तं मानतुङ्गमवशासमुपैति लक्ष्मीः।